विभु विभुविश्वनादं जगन्नादनादं सदानन्दभाजं भविभूभ्यभूतेश्वरं भूतनादं शिवं शङ्करं शम्भुनिसानमे गलारुण्डमालुं तनासत्पजालम् महाकालकालं गणेशादपालं जटाजूटगङ्गोत्तरं वैरिशालं शिवं शङ्करं शम्भुमिसानमे मदमकारं मण्डनं मण्डयन्तं महामण्डलं भस्मभूषिन्तरं तम् अनादिं ह्यपारं महामोहमरुं शिवं शङ्करं शम्भुमे स्यं वटोनिवासं महातत्तःहासं महापापनासं सदा सुप्रकाशं गिरीशं गणेशं सुरेशं महेशम् शिवं शङ्करं शिम्भुमि सानमे गिरीन्द्रपजा गिरौ सौस्थितं सर्वदा पन्नगेहं परब्रह्म ब्रह्मादिविर्वञ्जमानं शिवं शङ्करं शिम्भुमि कपालं त्रिशूलं काराब्जं ददानं पदभ्योजनं रायकामं ददाहम् वलिवद्धयानं सुरानं प्रधानम् शिवं शङ्करं शम्भुमे सानमे सदच्छन्द्रगात्रं घनानं दपात्रम् त्रिनेत्रं पवित्रं धनशैश्च मित्रम् अपर्णा कलत्रं सदा सच्चरित्रं शिवं शङ्करं च भूमे सानमे हरं सत्पहारं सिथाभूविहारं भवं वीदसारं सदा निर्विकारम् स्मसाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शिम्भुमि स्यं सानमे स्वयैय प्रपत्ति नरसूलपानि पठितोत्तरत्रं पिका सुपित्रं सुधान्यं सुमित्रं कलत्रम् विचित्र्ये महाराज्य प्रयाति